नारायण हृदय स्तोत्रम विनियोगः अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गव ऋषिः अनुष्टुप छंदः श्री लक्ष्मी नारायणो देवता ओम बीजं नमश्शक्तिः नारायणायेति किलकं श्री लक्ष्मी नारायण प्रीत्यर्थे जपे विनियोगः करन्यासः ओम नारायणं परम ज्योतिरिति अंगुष्ठाभ्यां नमः नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः नारायणः परो देव नारायणः परो देव इति मध्यमाभ्यां नमः नारायणः परम धामेति अनामिकाभ्यां नमः नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः विश्वं नारायण इति करतलकर पृष्ठाभ्यां नमः अंगन्यासः नारायणं परम ज्योतिरिति हृदयां नमः नारायणः परम ब्रह्मेति शिरसे स्वाहा नारायणः परो देव इति शिखायै वौषट् नारायण परम धामेति कवचाय हुं नारायणः परो धर्म इति नेत्राभ्यां वौषट् विश्वं नारायण इति अस्त्राय फट् दिग्बन्धः ओम ऐन्द्र्यादि दशदिशम् ओम नमः सुदर्शनाय सहस्राराय ओम पट् बध्नामि नमश्चक्राय स्वाहा इति प्रतिदिशं योज्यम् अथ ध्यानम् उद्यादादित्य संकाशं पीतवासं चतुर्भुजं शंखचक्र गदापाणिं ध्यायेल्लक्ष्मीपतिं हरिं त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चातन्तभोगी तन्मध्ये भूमिपद्माङ्कुश शिखरदलं कर्णिकाभूतमेरुं तंत्रस्थं शान्तमूर्तिं मणिमयमुकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिज नयनं सन्ततं चिन्तयामि अथ मूलाष्टकम् ओम नारायणः परम ज्योतिरात्मा नारायण परः नारायण परम ब्रह्म नारायण परो नमोस्तुते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोस्तुते नारायणः परम धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोस्तुते नारायणः परो विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोस्तुते नारायणाद्विधिर्जातो जातो नारायणात् भवः जातो नारायणादिन्द्रो नारायण नमोस्तुते रविर्नारायणस्तेजः चन्द्रो नारायणो मह वह्निर्नारायणः साक्षात् नारायण नमोस्तुते नारायण उपास्यः स्यात् गुरुर्नारायण परः नारायणः परो बोधो नारायण नमोस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोस्तुते अथ प्रार्थना दशकम् नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः भावार्थकृद्भावातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे त्वदन्यस्त्रातास्ति त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् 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 सिद्धिर्भवेत् साध्या सर्वदा विभो पापी नाम हमे वाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाहं नैव सृष्टश्चेन्न स्यात्तव दयालुता आमयो नावसृष्टश्चेदौषधस्य
पृथोदयः पापसंघ परिश्रान्तः पापात्मा पापरूपधृत त्वदन्यः कोत्र पापेभ्यस्त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकामतः परं यः पठे शृणुयान्ति नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयं स्तोत्रं यदि चेत्तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः कृत्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयं चैव तथा नारायणात्मकं जपेद्य सकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मीहृदयं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् पुनर्नारायणं जाप्यं सकलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मीहृदयं स्तोत्रं सर्वकामप्रकाशितं तद्वच्च पादिकं कुर्यादेत् संकलितं शुभं सर्वान् कामान् वाप्नोति आदि व्याधि भयं हरेत् गोप्यमेत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकै पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत्सुधि यत्र एतत् पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकं भूतपैशाच भयं नैव तु सर्वदा लक्ष्मीहृदयं प्रोक्तं विधिना साधयेत् सुधीः भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः इत्यथर्वरहस्ये उत्तरभागे नारायणहृदयं स्तोत्रं सम्पूर्णम्।